ఆ ప్రసంగం ఒకటి బాగానే కానీ మంగళార్థమే మంగళ అందుకే వాగాధ్యాయ సంతృప్తి రాశారు అందుకనే అక్కడ కూడా బాగా మంగళార్థంగా కూడా చెప్పారు. కానీ అదే వీటిల్లో మల్లినాథ వ్యాఖ్యానంలో మంగళార్థంగా లేదు నాకు. బకారానికి 5 పదాలు వస్త్రము వపుకు ఇవన్నీ బకారంతో మొదలయ్యాయి కాబట్టి ఈ 5 ఉండాలన్నారు. అందుకని అక్కడ బకారానికి అక్కడ ఏ విశేషం లేదు. అదే చమత్కార ఈ 5 అర్థాలని కాదు. ఇది అర్థవంత వర్ణాహ ఉతనా అని భాషలో ప్రచారం వచ్చింది. అర్థవంత వర్ణాహ ఉతనా అర్థవంత వర్ణాహ ఉతనా ఇత్యుక్తే పర్పసే एव इदं वर्तते चिन्तनं कूप सूप यूप इति पदत्रयं स्वीकृतं तत्र पर्पसे नास्ति क्षम्यतां प्रत्याहारान्निके अस्ति द्वितीयान्निके अस्ति नाम कूपः सूपः यूपः इति पदत्रयम् इदानीं कूपः इत्यत्र ककारः अस्ति कूप इति सामान्यतया त्रिष्वपि अस्ति यूपसूप इत्यादि सर्वत्र कूपः इत्यत्र ककारः अस्ति यूप इत्यत्र यकारः अस्ति सूपः इत्यत्र सकारः अस्ति. इदानीं कूपादेव अर्थः ककारस्य वा न वा इति चर्चा. अत्र साम्यमस्ति इति कृत्वा उक्तं तावदेव. वस्त्रं वपुः वा इत्यादिषु वकारः आद्यः वर्तते, परन्तु अस्य वकारस्य अयमर्थः नास्ति. तत्र महता वर्णं कूप सूप यूप इत्यादिकं विचार्य अन्ततो गत्वा किं साधितुम् इत्युक्ते केचन वर्णाः अर्थवन्तः केचन अनर्थकाः इति आरम्भे उक्तम्. अन्ततो गत्वा वर्णाः अनर्थका एव इति सिद्धान्तः. वर्णाः अनर्थकाः, वर्णसमुदायः अर्थवान्. वर्णाः अनर्थकाः यदि क्वचित् कस्यचन वर्णस्य अर्थः अस्ति तर्हि अस्तु नाम, परन्तु वर्णाः अनर्थकाः. कस्यचन वर्णस्य अर्थः अस्ति इति कृत्वा सर्वेषामपि वर्णानाम् अर्थः भवेत् इति आचार्यः नास्ति. येषां वर्णानाम् अर्थः सम्भवति, लोके सिद्धः अस्ति, तेषां वर्णानाम् अर्थः अस्ति. येषां वर्णानाम् अर्थः नास्ति ते अनर्थकाः. एकः वर्णः अर्थवान् इति कृत्वा सर्वैरपि वर्णैः अर्थवद्भिः भवितुं न शक्यते. एकः वर्णः निरर्थकः इति कृत्वा सर्वैः वा वर्णैः अनर्थकैरपि भवितुं न शक्यते इत्युक्तम्. अवगतं वा? मया किञ्चित् वेगेन उक्तवान्. पट्टसान्निके अस्ति इदं सर्वं. क्षम्यतां, पट्टसान्निके नास्ति, प्रत्याहारान्निके अस्ति. प्रत्याहारान्निके वर्णविचाराः कृताः सन्ति. पट्टसे अयं विचारः पट्टसे नास्ति. भवतु, वयं कालान्तरे यदि भगवान् अनुग्रहीयात् अपि तत् पश्यामः. इदानीं प्रकृतिम् अनुसरामः. प्रकृते क्वावामश्च इति सूत्रमारभ्य द्रष्टव्यमस्ति. क्वावामश्च इति सूत्रं कर्मण्यम् इति सूत्रम् अनन्तरमिदं वर्तते. क्वा वा मः, क्वा वा मः नाम पेद्यधातोः बाधातोः मान् धातोश्च अन्तर्यः भवति कर्मणि उपपदे इत्यतः कर्मण्यम् इति सूत्रात् कर्मणि अनुवर्तते. तेन कर्मणि उपपदे एतेभ्यः धातुभ्यः अन्तर्यः भवति. तेन कर्मणि उपपदे सर्वेभ्यः धातुभ्यः अन्तर्यः पूर्वसूत्रेणेव सिद्धः. एवम् अत्रोक्तधातुभ्यः अपि पूर्वसूत्रेणेव अन्तर्यः सिद्ध्यत्येव खलु इत्युक्ते अन्तर्यः पूर्वसूत्रेण प्राप्नोति एतेभ्यः धातुभ्यः अपि, परन्तु तमनं बाधित्वा अत्र अन्यत् सूत्रम् उच्यते आत्मप्रत्ययः इति सूत्रम्. आदन्तधातोः कर्मणि उपपदे कप्रत्ययो भवति इति तस्य अर्थः. एवञ्च इमे वा वा मा इत्येते धातवः आदन्ताः इति कृत्वा उत्सर्गतया प्राप्तमणं बाधित्वा अनेन सूत्रेण अपवादः कप्रत्ययः स्यात्. अयम् अपवादभूतः कप्रत्ययः एतेभ्यः धातुभ्यः मा भवतु इति कृत्वा पुनः अत्र इदं सूत्रं गच्छते. वावाम धातुभ्यः अपि वावामाभ्यः धातुभ्यः अपि
अपि कर्मण्युपपदे अण्प्रत्ययः एव भवति। बाधकबाधनार्थम् इति उच्यते। बाधकम् आत्मसर्गे कः इति सूत्रं, तस्य बाधनार्थम् इदं सूत्रं वावामस्ति इति सूत्रम्। तदेव अत्र कौमुदीपङ्क्तौ अस्ति कापवादः, कप्रत्ययस्य अपवादपूर्वम् इदं सूत्रं। कप्रत्यय अपवादभूतः अयं योगः अथवा अयम् अण्प्रत्ययः। उदाहरणं तत्र स्वर्गपायः इति उदाहरणं। स्वर्गं पयति इत्यर्थे। पयति इत्युक्ते द्वे शब्दाः स्पर्धायां शब्दे च इति धातुः अस्ति। द्वे शब्दाः स्पर्धायां शब्दे च। आह्वानं स्पर्धा अभिभवः इत्यादिकम् अत्र अर्थः। स्वर्गं पयते अथवा स्वर्गं पयति उभयत्र सम्भवति। द्वेभ्यः नीत्वा तु परस्मैपदात्मनेपदम् उभयमपि भवति। अतः स्वर्गं पयते स्वर्गं वयति इत्यर्थे स्वर्गोपपदपूर्वक वा धातोः अथवा क्रिये धातोः अनेन सूत्रेण अण्प्रत्ययः स्वर्ग नस् द्वे अण् इत्यस्ति। अत्रापि लौकिकविग्रहे स्वर्गं पयति इति द्वितीया भवति। अलौकिकविग्रहे अत्रापि षष्ठी एव भवति। अतः स्वर्ग नस् द्वेन्यु आ इत्यस्ति। अनुबन्धलोपे समुदायस्य समासंज्ञा प्रातिसंज्ञा सुपः लिपि सति स्वर्गा वा स्वर्गा द्वे आ इत्यस्ति। तर्हि द्वे इत्यत्र एकारस्य आदेशोपदेशे इति सूत्रेण आकारः स्वर्गा वा आ। इदानीम् आतो युक्तिं कृतोः इत्यनेन उदागमः। तेन स्वर्गत्वाय स्वादिकारेषु कृतेषु स्वर्गत्वायः इति वक्तुं शक्यते। स्वर्गत्वायः नाम स्वर्गाह्वाता, यः स्वर्गम् आगच्छ इति आह्वयति इति एकः अर्थः। अथवा स्वर्गं यः अभिभवितुम् इच्छति सः स्वर्गत्वायः। नाम स्वर्गं जेतुं यः इच्छति, शब्दार्थः स्वीक्रियते तर्हि स्वर्गं प्रति आगच्छतु इति आह्वाता भवति स्वर्गत्वायः। जेतुम् इच्छा भवति तर्हि स्वर्गं यः अभिभवितुम् इच्छति, यः जेतुम् इच्छति सः स्वर्गत्वायः। अनन्तरं द्वेनि धातुः, द्वेनि कंसन्तानि इति धातुः तन्तुं पयति इत्यर्थे। तन्तु इत्युपपदपूर्वक द्वेनि धातोः अनेन सूत्रेण अण्प्रत्ययः। पूर्वोक्ता सर्वा प्रक्रियायां भेदः नास्ति। तन्तु वायः इति सूच्यते। प्रक्रियायां भेदः नास्ति इत्युक्ते मया प्रक्रिया नोक्ता पुनः। एवं धान्यमायः, धान्यं मायते इत्यर्थे धान्यरूपकर्मणिपदे मां दानि इत्यस्मात् धातोः अण्प्रत्यये धान्यमायः इति सूच्यते। अथवा मेन् धातुः स्वीकर्तुं शक्यते। तेनापि धान्यमायः इत्येव रूपं भवति। धान्यं मयते इत्यर्थः। एतावत्पर्यन्तं सर्वेषां स्पष्टमस्ति इति अहं चिन्तयामि। तन्तु इत्युक्ते सूत्रम् एवं। नाम यः तन्तुं नाम वायति सः तन्तुवायः। नाम एतत् कः वस्त्रनिर्माता तन्त्रे यः वस्त्रं निर्माति सः तन्तुवायः। तन्तुवायः అంటే మాలాంకరం అదేంటి तन्तुः दारं कदा दारं अत्र अन्यः प्रश्नः पृच्छ्यते। तन्तुपदस्य नाम सूत्रमित्यर्थः इत्युक्तं तर्हि मालाकारः तन्तुवायः भवति वा न वा इति अर्थं చెప్పచ్చు కదా అడిగాను। तस्मिन् अर्थे प्रयोगः नास्ति। तन्तुवायशब्दाः कस्मिंश्चित् अर्थे रूढाः। यः वस्त्रनिर्माणं करोति सः तन्तुवायः। చేనేత కాదు। यः
मालादिकं निर्माति सः तन्तुवाय शब्देन संस्कृतलोके नाम रूढिः नास्ति। प्रसिद्धिः। पुष्पाणि स्वीकृत्य सूत्रमाधारीकृत्य परन्तु वेद तन्तुसन्ताने इति धातुः। वेद धातुः तन्तुसन्तानार्थे अस्ति। तन्तुसन्तानः इत्युक्ते तन्तूनाम् आधिक्यं तत्र तत्र पुष्पस्य प्रसङ्गः नास्ति इत्युक्त्वा तादृशार्थे प्रयोगः। अरे आत्मशक्ति विकासेन सर्व विश्वात्मभावनः। आत्मशक्ति विकासेन विश्वात्मभावनः। ఆత్మశక్తి వికాసం అదే పత్తి దారలో అంతా డార ఎలా అయిందో శివుడు అంతా వ్యాపించాడు అర్థం అక్కడ. అది వేరు తల్లి. అదే మరి పత్తి దారంలో వ్యాపించి ఎలా అయిందో తంతువాయ శబ్దానికి శివుడు అనే అర్థం చెప్పిన అర్థం అంటే శివాలయ అనే అర్థం వస్తుంది. అందుకే అంత ఆలోచించాలి. మాట అన్ని కలిసిన అర్థం మాత్రం సూచే ఆత్మశక్తి వికాసేన मम माता अपि तादृश तत् सम्बद्धमेव अर्थं भ्रमिति अत्र एवं भवतीभिः अपि मातृसदृश कथनेन ఆత్మశక్తి వికాసేన ఒక డేరాగా విస్తరించబడి అంతా వ్యాపించాడు చూడండి. पुनः तां पङ्क्तिं वदन्तु भवत्यः। स्रगिव तिष्ठति वा पुनः उच्यताम्। स्रगिव तिष्ठति कः? भवतु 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 मम मात्रा अन्यद् उच्यते तत् सम्बद्धमेव उच्यते। मम माता कुत्रापि शैवागमेव अथवा कुत्रापि शिवपुराणेव प्रायः इदं पठितवती इति मन्ये। आत्मशक्तिविकासेन विश्वात्मना स्थितः। आत्मशक्तिविकासेन शिवो विश्वात्मना स्थितः। शिवः विश्वात्मना स्थितः। కుటీభావ మరి మారితే పోతుంది. డేరా ఎలా అయితే విస్తరింపబడిందో అలా శివుడు అంతా వ్యాపించాడు. ఇందాకో చదివి అసలు దాకా కుటీభావాద్యథాభాతి శివో విశ్వాత్మనా స్థితः అని శ్లోకం. అది ప్రకాశం లేదో ప్రకాశంలో లేదో అదే ప్రకాశం గుర్తులేదు. एवं वयं अग्रे सरामः। एवं स्वस्य प्रकाशात् एवं एकस्य पदस्य संस्कृते बहवः अर्थाः सन्ति। तत्र अयमेव अर्थः इति वयं निश्चित्य नाम कुत्रापि मञ्जूषायां स्थापयितुं नैव शक्नुमः। इदं सर्वत्रापि नाम शक्त्या एव एतावन्तः अर्थाः भवन्ति। पुनः लक्षणया व्यञ्जनया वयं वदामः तर्हि इतोपि अनन्ताः अर्थाः भवितुमर्हन्ति। ग्राहः ग्राहः नाम अन्यः। भवतु वयं तदेव तन्तून् वयति इत्यर्थः। तत्र तन्तुवायः इत्युक्ते तन्तुपदेन सूत्रम् उच्यते। यः वस्त्रनिर्माता सः एव तन्तुवायः। अत्र బహుళీ సమాసం అయితే శివుడు అవుతుంది. బహుళీ సమాసం శివుడే. బహుళీ సమాసం చెప్పాలంటే ఇట్లా చెప్పడానికి లేదు. తంతుని వయతి అనే అర్థంలో బహుళీ సమాసం చెప్పడం కుదరదు. ఎస్ సహా రావాలి ఎస్ సహా రావాలని కాదు. తంతుని వయతి అని తిన్నంత ఉంది ఇక్కడ. తిన్నంత బహుళీ సమాసం చెప్పకూడదు. నువ్వు బహుళీ సమాసం చెప్పాలి అంటే ఏం చెప్పాలి? తంతువు వాయః ఎస్ సహా తంతువాయః అనేది చెప్పచ్చు. లేదా తంతువు వయః ఎస్ సహా అన మళ్ళీ తంతువు అంటే అర్థం ఏంటి, వయః అంటే అర్థం ఏంటి అని నిర్వచించి చెప్పాలి బహుళీ సమాసం.
లేదు శివుడే శివ విశ్వాసన స్థిత ఇది అక్కడ శివ విశ్వాసన స్థిత తల్లి, కానీ అక్కడ పూర్తి పంక్తి పంక్తి పదం ఉండదు. పంక్తి చెప్పు తంతు పదం లేదు. పంక్తి పదం లేకుండా శివుడు అలా పత్తియే దారుగా విస్తుంది అంతా నువ్వు అర్థం చెప్పావు. పంతు అనే దానికి పత్తి అని అర్థం చెప్పి పత్తిలాగా మొత్తం దారం ఎక్కడ వచ్చింది? దారం ఎక్కడ తంతు నుంచి వచ్చింది? దారం ఎక్కడ వస్తుంది? దూది నుంచి వస్తుంది. పత్తి మా అమ్మగారు భావంగా చెప్తున్నారు, శ్లోకంలో లేదు, కనిపించలేదు. లేకపోతే ఏంటి? అది దారం ఎక్కడ వస్తుంది? పత్తి నుంచి వస్తుంది. శ్లోకంలో ఆత్మశక్తి వికాసేన శివ విశ్వాత్మన పదం కానీ ఏ సూత్ర పదం కానీ కనిపించలేదు నాకు. లేదు, కనబడు. ఆత్మశక్తి వివాహంతోనే అంతా ప్రకాశించేది. ప్రతియే దారుముగా అంతా విస్తున్నబడి. అవునా? అది మనం పదం కనిపించాలి కదా, ప్రత్యేక చూపించాలంటే. अनन्तरं आत्मसर्गे कः? आत्मसर्गे कः इति सूत्रम्? आतः अन्तसर्गे कः? कर्मणि इत्यन्वयते कर्मणि अनुपसर्गे आदन्तधातोः कप्रत्ययो भवति इत्यर्थः। कर्मणि उपपदे उपसर्ग भिन्ने उपसर्ग भिन्नात् उपसर्गरहितात् धातोः अनुपसृष्टात् धातोः कप्रत्ययः भवति। कर्मणि उपपदे अनुपसृष्टात् धातुः कप्रत्ययो भवति इत्यर्थः। तदेव अनुपसृष्टात् धातोः इत्युक्ते उपसर्गः पूर्वं नास्ति चेत् तात्पर्यम्। उपसर्ग पूर्वोच्चारणरहित धातुः। उपसर्गरहित धातुः इत्युक्ते धातुः सर्वदा उपसर्गरहितः एव भवति। धातोः उपसर्गस्य च सम्बन्धः कः इत्युक्ते ते प्राग्धातोः अस्ति इति कृत्वा धातोः अव्यवहितपूर्वत्वेन उपसर्गस्य उच्चारणं भवेत्। तादृश उपसर्गपूर्वोच्चारण रहित धातोः कप्रत्ययो भवति इति सूत्रार्थः। आदन्तधातोः एवम् तदेव अत्र उच्यते। आदन्तात् धातोः अनुपसर्गात् कर्मण्युपपदे कप्रत्ययः स्यात् न अण्। अपवादः इति कृत्वा अत्र अण् न भवति इति सूच्यते। एवमेव अत्र वासरूपन्यायः अपि न प्रवर्तते इति सूचयितुं पुनः न अण् चिन्तनीयं। वस्तुतः न अण् इत्यस्य अपेक्षा नास्ति। पूर्वं कापवादः इति पूर्वमेव उक्तम्। अतः अण्प्रत्ययस्य अयम् अपवादः कः भवति इति ज्ञातम्। अतः अत्र अणः प्रसक्तिरेव नास्ति इति स्पष्टम् अस्ति। परन्तु क्वचित् वासरूपन्यायं स्वीकृत्य पुनः अपवादभूत अण्प्रत्ययस्य विकल्पेन प्रवृत्तिः स्यात् वा इत्युक्ते तदपि नास्ति इति वक्तुं पुनः न अण् इति उच्यते इति चिन्तनीयम्। किमर्थं वासरूपन्यायः नास्ति इत्युक्ते असारूप्यं च अनुबन्धलोप अनन्तरं द्रष्टव्यम्। अत्र अनुबन्धलोप अनन्तरं सारूप्यमेव अस्ति, असारूप्यं नास्ति इति कृत्वा अत्र पुनः अण्प्रत्ययस्य प्रसक्तिरेव नास्ति, कप्रत्ययः एव भवति। गां ददाति इत्यर्थे गोरूपकर्मणि उपपदे दाञ् धातोः कप्रत्ययः गो नस्सु दा का पूर्वोक्त सर्वा प्रक्रिया सुब्लिकादिकं सर्वं प्रवर्तते। तेन गो दा आ इत्यस्ति। इदानीं दा इत्यत्र आकारस्य आतो लोप इत्यनेन लोपः। गा गो दु आ गोदा सुबादिष्टानिष्कृतेषु गोदः इति सूच्यते। गोदः तदेव अत्र सूक्तम्। आतो लोपः गोदः। अनन्तरं पार्ष्णित्वं पार्ष्णिं त्रायते इत्यर्थे पार्ष्णि रूपकर्मोपपदे त्रयीं धातोः अनेन सूत्रेण कप्रत्ययः। पूर्वोक्ता सर्वा प्रक्रिया पार्ष्णि त्रयी त्रयी इत्यत्र ऐकारस्य पुनः आकारः आदेश उपदेशेषु इत्यनेन पार्ष्णि त्रयी तत्र पुनः आकारलोपः त्रा इत्यत्र आकारस्य तेन पार्ष्णित्र सुबादिष्टादिष्कृतेषु पार्ष्णित्वम् इति सूच्यते। अनुपसर्गे किम्? अनुपसर्गे उपपदे एव इत्युक्तम्।
अर्थात् कर्म उपपदत्वेन भवेत् एवं धातुः अनुपसृष्टः भवेत् उपसर्गसम्बन्धरहितः भवेत् किमर्थमेवम् उक्तम् इत्युक्ते गोसन्धाय इत्यादिषु कप्रत्ययवारणार्थम् गां सन्ददाति इत्यर्थे गोरूपकर्मयुक्पदे समित् उपसर्गपूर्वक दां धातोः अण्प्रत्ययः एव भवति कप्रत्ययो न भवति यतः अत्र कर्म उपपदत्वेन अस्ति चेदपि समित् उपसर्गः अस्ति इति कृत्वा यदि अस्मिन् सूत्रे अनुपसर्गे इति पदमस्ति तदा अत्र वारयितुं शक्यते यदि अनुपसर्गे इति पदं नास्ति तदा अत्रापि प्राप्नोति तत्र वारणाय अनुपसर्गे इति वक्तव्यमेव अनन्तरम् आदन्तधातुः कश्चन स्वीक्रियते ज्या धातुः ज्यावयोः ब्रह्म जिनाति इत्यर्थे ब्रह्मरूपकर्मोपदपूर्वक ज्या धातोः किं रूपं भवति इति शङ्का तत्र आतोनुपसर्गे कः इत्यनेन कप्रत्ययः अनेन वक्तव्यः ब्रह्मरूपकर्म अत्र अस्ति आदन्तः धातुः ज्या इति अस्ति इति कृत्वा अत्र अनेन आतोनुपसर्गे कः इत्यनेन कप्रत्ययः प्राप्तः एवं कप्रत्यये प्राप्ते अत्र वार्तिकम् आरभ्यते कविधौ सर्वत्र सम्प्रसारणिभ्यः गः नाम यत्र धातुः सम्प्रसारणी वर्तते नाम सम्प्रसारणम् अस्मिन् वा अस्ति इति सम्प्रसारणी इति वक्तव्यं नाम सम्प्रसारणयोग्य सम्प्रसारणम् इत्युक्ते इज्जनसम्प्रसारणं नाम यत्र यणः स्थाने इकां प्रवृत्तियोग्यता वर्तते यदि तादृशः धातुः भवति यदि तादृशधातोः कप्रत्ययः विवक्षितो भवति तदा तादृशधातोः कप्रत्ययो न भवति परन्तु डप्रत्ययः भवति इति वक्तव्यम् इति अनेन उच्यते कविधौ सर्वत्र सम्प्रसारणिभ्यो डः कविधौ कविधाने यत्र धातौ सम्प्रसारणप्रवृत्तियोग्यता वर्तते तादृशधातोः कप्रत्ययो न भवति परन्तु डप्रत्ययः भवति एवञ्च इदानीं ब्रह्म जिनाति इत्यर्थे ब्रह्मरूपकर्मोपपदक ज्याधातुः अस्ति ज्याधातुः अस्ति इति कृत्वा अत्र ज्याधातुः कीदृशः इत्युक्ते सम्प्रसारणप्रवृत्तियोग्यः तर्हि ज्या इति द्वितीयमेव अत्र नाम द्वितीयः एव धातुः अस्ति इति कृत्वा ज्या इति धातुः सम्प्रसारणप्रवृत्तियोग्यः अस्ति इति कृत्वा यदि एवंविध सम्प्रसारणप्रवृत्तियोग्यता अपतः धातोः कप्रत्ययः इष्यते तदा कप्रत्ययो न भवति परं डप्रत्ययः भवति इत्युक्तत्वात् अनेन डप्रत्ययः क्रियते तेन ब्रह्म ज्या डा इति भवति डा इत्यत्र डप्रत्ययस्य डित्वम् अस्ति इति कृत्वा डित्वसामर्थ्यात् लभस्यापि तेर्लोपः इत्यनेन आकारस्य लोपः ज्या इत्यत्र आकारस्य लोपः तेन ब्रह्म ज्या आ इति वर्तते ज्या इत्यत्र आकारलोपे ब्रह्मजी आ ब्रह्मज्या सुबालिष्कार्येषु कृतेषु ब्रह्मज्या इति सिद्ध्यति ब्रह्मज्यः यदि अत्र कप्रत्ययः स्यात् तदा कप्रत्ययस्य कित्वात् ग्रहिज्या इति सूत्रेण तत्र सम्प्रदानं नाम प्रवृत्तं स्यात् तद्वारणाय अत्र डप्रत्ययः उच्यते सम्प्रसारणप्रवृत्तियोग्यता मात्रं पर्याप्तं सम्प्रसारणं नाम प्रवृत्तं भवेत् इति अत्र वार्तिके नोक्तं यदि सम्प्रसारणप्रवृत्तियोग्यता अस्ति तदा तादृशधातोः कप्रत्ययो न भवति कप्रत्ययं बाधित्वा डप्रत्ययो भवति इति वक्तव्यम् जिनाति इति प्रक्रिया तिङन्ते अस्ति तिङन्ते भवति ज्याधातोः प्रक्रिया ज्याधातोः
स्नाप् प्रत्ययः ज्या लट् ज्या लट् तिप् ज्या ति इदानीं शप् प्राप्तः शपं बाधित्वा स्नाप् प्रत्ययः कथं नाम स्नाप् प्रत्ययः ज्या स्ना स्ना ति इत्यस्ति इदानीं स्नाप् प्रत्ययं निमित्तीकृत्य ग्रही इत्यत्र ज्या इत्यत्र सम्प्रसारणं यकारस्य सम्प्रसारणानन्तरं नाम हलः इत्यनेन दीर्घः तदनन्तरं एवं नित्वद्भावं निमित्तीकृत्य नित्वद्भावः अस्ति तर्हि तत्र निमित्तमस्ति इति कृत्वा नाम सार्वधातुकमपि अपित् सार्वधातुकं नीत्वस्य नित्वत्वं नाम नित्वम् अत्र लब्धमिति कृत्वा सम्प्रसारणानन्तरं किं भवति ज्या ना एवं ज्या ना ति इत्यस्ति ज्या इत्यत्र यकारस्य सम्प्रसारणं तेन जु इ आ ना ति इति जातं जु इ आ ना ति जु इ आ इत्यनेव सम्प्रसारणाच्च इत्यनेन पूर्वरूपं तेन जि ना ति इति जातम् इदानीं पुनः हलः इत्यनेन पुनः दीर्घः जी नाति इति जातं पुनः क्वादीनां ह्रस्वः इत्यनेन ह्रस्वः भवति तेन जिनाति इति सिद्ध्यति इयं प्रक्रिया नाम जिनाति इति नाम तिङ् प्रक्रियायां द्रष्टव्या इदानीं प्रकृते ब्रह्म जिनाति इत्युक्ते ब्रह्मोपरपूर्वक जाधातोः अनेन वार्तिकेन डप् प्रत्ययः इति वक्तव्यम् एवं ब्रह्मपदस्य बहवः अर्थाः ब्रह्म नाम वेदः अथवा ब्रह्मचर्यादिकमपि भवति ज्या वयोमानम् इति धातुः नाम एकवारं कोशे पश्यन्तु महोदय ब्रह्मज्यः इत्यस्य अर्थः कः इति वयं किमपि वक्तुं शक्नुमः परन्तु लोकशास्त्रप्रसिद्धः अर्थः अस्माभिः द्रष्टव्यः इत्युक्ते कोशे एव प्रमाणम् एकं क्षणं तथा वयं द्रष्टुं शक्नुमः अन्यथा जामिता भवतु कदापि न पश्यामः एवं एवं तादृशं वस्तुतः ब्रह्मज्ये इति पदम् एतत् तत् वस्तुतः अन्यथा नैव चिन्तयन्तु एतत् मोनियर् विलियम्स् अयं कोशः वस्तुतः अस्माकम् अभिप्रायं नैव अस्माकं साम्प्रदायसिद्धम् अभिप्रायं नैव प्रकटयति बहु विरलं प्रकटयति अयं विचारः बहुत्र शास्त्रज्ञैः अङ्गीकृतः वयं अगतिकगत्या अमुं कोशम् आश्रयितुं शक्नुमः न मम इदानीं सम्यक् अस्ति वा मोनियर् विलियम्स् कोशः वस्तुतः अस्माकं प्रमाणभूतः न भवति Just let me clarify my opinion. So just check the author or compiler. If it is compiled by reverend or pastor, mostly they have an attitude of manipulating all things. This is seen.
न एतत् सर्वमपि कस्यचित् नाम वर्गस्य प्रदर्शनार्थमेव अस्ति इति चिन्तनीयं मया तु एवमेव चिन्त्यते संस्कृतमूलं येषां नास्ति तेषाम् आदरः साम्प्रदायिकैः न कर्तव्यः भवन्तः पश्यन्तु ते सर्वेपि वैदेशिकाः ते संस्कृते श्रद्धावन्तः न संस्कृतं श्रद्धया पठितवन्तः ज्ञातवन्तः परन्तु एतत् संस्कृतविकासाय संस्कृतविकासः तेषाम् आशयः न क्रैस्तवविकासे एव तेषाम् आशयः 99% एक्सेप्शन् एकः वा प्रायः तत्र अन्तर्भूतो न भवति प्रायः 99% तादृशाः एव सन्ति अतः अस्माभिः मोनियर् विलियम्स् कोशः प्रमाणतया न स्वीकर्तव्यः इत्युक्ते तस्य अनादरः भवति इति न आग्रहः परन्तु तस्य आदरः अपि मास्तु इति मम आशयः वयं यावत्पर्यन्तं संस्कृतमूलमेव पश्यामः संस्कृतवाङ्मये तस्य प्रयोगम् अस्माकं उत्तमम् अस्माकं स्वकीयचक्षुषा यत्र नैव पश्यामः we have to cross check everything whatever it is told that is what mental decolonization I strongly believe we are in the state of what we call semi decolonization hardly we implemented our laws and all under the clutches of their invisible clutches. So please don't mistake me. I mean to say we have to cross-check each and everything whatever it is told. That is maybe in our tradition, that is maybe by them. But we can have a softened eye on our views. Because our ancestors, they told everything for the sake of our well-being. But this is not the same case with Westerners. They told everything for the sake of Christianity or for the sake of stealing the wealth of India. That is ultimate goal of them. अस्माकं यावत्पर्यन्तं संस्कृतमूलं नास्ति तावत्पर्यन्तम् अस्य पदस्य इदमेव इति नैव स्वीकर्तव्यं नैव चिन्तनीयं विशिष्य आङ्ग्लकोशादिप्रामाण्येन वैदेशिककर्तृक आङ्ग्लकोशादिप्रामाण्येन नैव चिन्तनीयम् अस्मत्कर्तृकः इत्युक्ते भारतीयकर्तृककोशेन क्वचित् तस्य नाम आदरः भवितुमर्हति तत्रापि एतत् गुहन् अस्ति साङ्कृत्यायन इत्यादयः केचन सन्ति ते वस्तुतः भारतीयाः जन्मना परन्तु कर्मणा वाचा वैदेशिकाः तेषामपि वचः नैव विश्वसनीयम् यावत्पर्यन्तं वयं स्वकीयचक्षुषा अस्माकं ग्रन्थेषु तत्र विद्यमानपङ्क्तिः पठित्वा न जानीमः तावत्पर्यन्तम् एवंविध सो काल्ड् स्कालर्स् वचनानि नैव आदरणीयानि भवति इदम् अत्र दत्तं यदि अस्य अस्माकं शास्त्रे प्रामाण्यमस्ति भवतु A question of Brahmin or terms mentioned several times in Atharva Veda as expressing a heinous crime which involves pervert Veda into it. No, I still I cannot. So we have to no we have to read the Brahmana. We have to check the actual mantra and then the bhashya of which is of that particular mantra. Then only we have to conclude it. Because this is what manipulation. न छन्दसि तथा नास्ति छन्दसि इत्यस्ति तर्हि छन्दस्येव यदि छन्दसि इति नास्ति लोकवेदयोः साधारणतया सर्वमपि अष्टाध्यायीसूत्रं लोकवेदसाधारणं भवति यत्र विशिष्य छन्दसि इति वर्तते तत्र छन्दस्येव भवति लोके तन्न भवति इदमपि इदं वेदेपि भवितुमर्हति यदि छन्दसि इत्यस्ति तर्हि तद् वेदे एव भवति लोके न भवति इदं लोकवेदसाधारणं भवति तत्र ब्राह्मणे तथा अस्ति परन्तु तत्र मन्त्रः कः मन्त्रे अर्थः कः तत्र अस्माकं भाष्यकर्तृभिः वेदभाष्यकर्तृभिः कः अर्थः तत्र उक्तः इत्यादिकं सर्वं दृष्ट्वा अस्माभिः द्रष्टव्यं ते किमर्थमहं वदामि इत्युक्ते एकम् आर्टिकल् अस्ति सायणाचार्यान्
दूषित्वा वैदेशिकैः आर्टिकल् लिखितमस्ति। सायणाचार्याः इत्युक्ते अस्माकं कर्मप्रमाणं भवति। ते वेदमन्त्रं किमपि पठित्वा स्वकीयबुद्ध्या अर्थं भ्रान्तः भवन्ति, जल्पन्तः भवन्ति। अस्माकं प्रमाणम् अस्माकं सम्प्रदायसिद्धानां सम्प्रदायसिद्धेषु तत्र शबरस्वामी वा अथवा सायणाचार्याः वा एते अस्माकं प्रमाणं। यदि अस्मान् निन्दन्ति दयानन्दसम्प्रदाय अन्यायिनः भवतु नाम, परन्तु अन्यः कश्चन वैदेशिकः आगत्य अस्मान् निन्दति इत्युक्ते तन्न सहनीयं। वयं 500 वयं 75% भवितव्यम् अस्माभिः। सायणभाष्यं दयानन्दस्वामिनः एवम् अन्ये च केचन अर्वाचीनाः नाम तिरस्कुर्वन्ति। एतावता नार्थः अन्यः कश्चिदपि आगत्य इदं भाष्यं तिरस्करोतु। सः कः निन्दितुं? वेदभाष्यस्य महतः कर्तुः सायणाचार्यस्य। भवतु वयं वस्तुतः इदं मम कथं वक्तव्यं, मम स्वाभिप्रायः। भवन्तः अत्र सर्वेपि सहमतिं दद्युः इति मम आग्रहः नास्ति, भवन्तः अपि चिन्तयन्तु। परन्तु एवंविध युद्धं अन्तर्युद्धं प्रायः 200 वर्षात् देशे जातमस्ति, जायमानमपि अस्ति। तेषां लक्ष्यमन्यत्। अस्माकं शास्त्रज्ञानां तेषां भाष्यादिरचनायां रचनानां च लक्ष्यमन्यत्। लक्ष्यभेदेन विवरणभेदः भवति, लक्ष्यभेदेन प्रदर्शनभेदः भवति, लक्ष्यभेदेन कथनभेदः भवति, लक्ष्यभेदेन चिन्तनभेदश्च भवति। भवन्तः एतत् मोनियर् विलियम्स् कोशे नैव दृष्टिं ददति इति मम आग्रहः नास्ति, भवतु। परन्तु तच्च अगतिकच्च भवेत्। तत्र सर्वात्मप्रमाणबुद्धिरपि मा अभूत्य मम कथने अन्ततो गत्वा तात्पर्यम्। ఇది ఇంకో కాన్సెప్ట్ అండి. వేదిక్ ఇండెక్స్ అన్నది వాళ్ళది కాదు, మన దేశానికి సంబంధించిన రాహుల్ సాంస్కృత్యాయనవత్ पश्यन्तु, तेषां पुट्टिपूर्वोत्तरादिकं ज्ञात्वा एव भवति इति विश्वासनीयं तत्, अन्यथा नैव। भवतु उत्तमं। भवन्तः एवं सर्वमपि पश्यन्तः भवन्तु। मम आशयः सर्वदा वयं जागरूकाः भवेम। यत् कश्चित् हठात् किमपि मादृशः ब्रवीति तर्हि तत्र प्रमाणबुद्धिः नैव भवितव्या। एवम् अग्रे जानीमः। अत्र सर्वत्र ग्रहणः रातश्चोपसर्गे। अत्र वार्तिके किमुक्तं? कविधौ सर्वत्र सम्प्रसारणनिर्घोषः इति। कविधौ सर्वत्र इति अस्ति इति कृत्वा अनुपसर्गे अपि एवम् उपसर्गे अपि धातोः अयं डप् प्रत्ययः भवति इति वक्तव्यम्। एवं कथनेन आम् इत्युपसर्गपूर्वक द्वे धातोः कप्रत्ययः यदा इष्यते तदा कप्रत्ययस्थाने डप् प्रत्ययः भवति इति वक्तव्यं। तदा आ वेन् ड इति जातं। पुनः अर्धविलोपः, दिक्वा तु विलोपः, आत्वम् आत्वा अनन्तरं विलोपः, आह्व सुबहिष्कारेषु चेत् आह्वः इति सिद्ध्यति। नाम एवं कथनं किमर्थम् इत्युक्ते यदि अत्र कप्रत्ययः स्यात् तदा अत्र वेन् इत्यत्र सम्प्रसारणं स्यात् कित्वमाश्रित्य। तत् सम्प्रसारणं मा भूत् इति कृत्वा पुनः अत्र डप् प्रत्ययः वार्तिकेन उच्यते। आह्वः Vedic index is written by some European. Yes, indeed. Because I am in this field since 20 years, but I am focused in this. I am focused in this particular task since at least 7 to 8 years. No. But you have several exposures. You have so many pros. That is a different issue. But you should not accept anything unless you cross-check
it like totally. If it is possible, try to cross check it up to 10 times or infinite times. Yeah, sure. So whatever it is visible, it is this. There is no meaning. There is no rule that should be bold. चन्द्रशेखर गुरूणामेव कथम् अस्ति तेषामेव कथमासीत् यत्किञ्चित् दृश्यते तन्नैव नाम विश्वसनीयम् एतदेव विनीतचैतन्यमहोदयः तु वदन्ति बहुकिञ्चित् दृश्यते दृश्यमानं सर्वमपि स्वर्णं न भवति आपाततः सर्वं दृश्यमानं जाज्वल्यमानं सर्वं स्वर्णमेव भासते न तावता जाज्वलनमानेन तत् स्वर्णं भवति इतोपि तत्र तदेव एवं प्रक्वः समानकृत्य नमस्ते अत्र सूत्रं किमस्ति आतोनुपसर्गे कः इति सूत्रमस्ति आतोनुपसर्गे कः इत्यस्य अर्थः कः कर्मणि उपपदे उपसर्गसम्बन्धरहितात् आदन्तात् धातोः कप्रत्ययः भवति इति अर्थः इदानीं तस्मिन् सूत्रे इदं वार्तिकमस्ति अत्र वार्तिके सर्वत्र पदमस्ति इति कृत्वा कर्मणि उपपदे कर्मणि उपपदे उपसर्गसम्बन्धरहितात् उपसर्गसम्बन्धसहितादपि कप्रत्ययप्रसङ्गे डप्रत्ययः भवति एवमेव कर्मणि केवलं साक्षात् उपसर्गे उपपदे धातुः कप्रत्ययप्रसङ्गे डप्रत्ययो भवति सर्वत्र तदेव अत्र सर्वत्र इति पदस्य तदेव फलितम् इत्युच्यते तत्र एकवारम् आतश्चोपसर्गे इति अस्ति परन्तु आतश्चोपसर्गे न इदानीम् अत्र सर्वत्र पदेन एवं तत्र आतश्चोपसर्गे सर्वत्र पदमेव अस्मिन् सन्दर्भे आतश्चोपसर्गे इत्यनेन कप्रत्ययो न भवति इति बोधयति सर्वत्र कथनमेव बोधयति एतावता कथनेन आतश्चोपसर्गे सूत्रं निष्प्रयोजनमिति नास्ति आतश्चोपसर्गे इति सूत्रं सप्रयोजनं तस्य नाम लक्ष्यान्तराणि सन्ति इदानीम् अत्र सर्वत्र पदस्य इदं लक्ष्यम् यत्र धातुः सम्प्रसारणयोग्यता नास्ति तादृश धातुः आतश्चोपसर्गे इत्यत्र ग्रहीतुं शक्यते इदानीम् अत्र किमुच्यते इदानीम् अत्र केवलं सम्प्रसारिणी धातुः ग्राह्यः सम्प्रसारिणी धातुः इत्युक्ते सम्प्रसारणप्रयुक्तयोग्यतावान् धातुः इदानीं आतश्चोपसर्गे इति सूत्रस्य सम्प्रसारणप्रवृत्तियोग्यवन्तः एव धातवः इति न सन्ति खलु सम्प्रसारणप्रवृत्तियोग्यवन्तः तद्रहिताश्च सर्वे धातवः तत्र गृह्यन्ते तत्र केवलं अत्र कप्रत्ययः नास्ति अत्र वार्तिकेन डप्रत्ययः सर्वत्र वार्तिके इदानीं
धातवः बहवः तत्र सम्प्रसारिणि धातवः इत्युक्ते यत्र धातोः सम्प्रसारणप्रवृत्तियोग्यता अस्ति तादृशसम्प्रसारणप्रवृत्तियोग्यतावान् धातुः। इदानीम् आतश्चोपसर्गे इत्यस्य उदाहरणं किमस्ति? पूर्वमेव नाम गोधः इति उदाहरणम्। इदानीं गोधः इत्यत्र क्षम्यतां, गोधः इति नास्ति, आतश्चोपसर्गे इत्यस्य उदाहरणम् एकवारं पश्यन्तु। आतश्चोपसर्गे तथा नास्ति, एकं सूत्रं आतश्चोपसर्गे इत्यस्य उदाहरणं वयं पश्यामः तर्हि नाम तत्र इतोपि स्पष्टता प्रस्थः शुक्लः प्रस्थः इत्यादि प्रस्थः इत्यत्र प्रायश्चोपसर्गपूर्वकस्थाधातुः। इदानीम् अत्र कथञ्चिदपि सम्प्रसारणप्रवृत्तियोग्यते एव नास्ति, अतः तत्र आतश्चोपसर्गे इति चरितार्थम्। सम्प्रसारणप्रवृत्तियोग्यता एव नास्ति, तत्र स्थाधातौ सम्प्रसारणप्रवृत्तियोग्यता तदेव यत्र तादृशसम्भवः नास्ति सः धातुः अत्र निमित्तम्। अत्र डप्रत्ययनिमित्तं किम् इत्युक्ते सम्प्रसारिणित्वं, नाम सम्प्रसारिणित्वम् इत्युक्ते सम्प्रसारणमत्वं, सम्प्रसारणवत्वम्, अत्र सम्प्रसारणवत्वं सम्प्रसारणवत्वम् इत्युक्ते सम्प्रसारणप्रवृत्तियोग्यता वत्वम् इति वक्तव्यं। एवम् एकवारं पुनः चिन्तयन्तु, वयमपि पश्यामः। अत्र व्याख्यानेपि तदेव उक्तम्, आतश्चोपसर्गे इति यदि डप्रत्ययः भवति तर्हि कित्वमस्ति इति कृत्वा कित्वमाश्रित्य कार्यान्तराणि भवेयुः, तानि मा भूवन् इति कृत्वा अत्र डप्रत्ययः इति उच्यते। तच्च आह्वः इदानीम् आह्वः प्रह्वः इत्यत्र कर्ण उपपदस्य नास्ति एव, अतः तथा न। अतः सर्वत्र पदात् यत्र आतश्चोपसर्गे इत्यस्य प्रवृत्ति योग्यता अस्ति तदपि बाधित्वा अनेन डप्रत्ययः एव भवति। एवम् अन्यथा अत्रैव आह्वः इत्यत्रैव कित्वमाश्रित्य सम्प्रसारणं स्यात्। आनिचोपसर्गपूर्वको क्वै धातुः, आतश्चोपसर्गे इत्यनेन कप्रत्ययः, इदानीम् आत्वादिकं भूत्वा इदानीं कित्वात् क्वा इत्यत्र बकारस्य सम्प्रसारणं स्यात्। परन्तु सर्वत्र ग्रहणात् आतश्चोपसर्गे अपि डप्रत्यये एव भवति इति वक्तुं तदेव अत्र उपसर्गे उपपदे आतोपि ड एव, न तु आतश्चोपसर्गे इति कः सर्वत्र ग्रहणात् इति तत्र हेतुः। परन्तु भवतीनां कथनात् पुनः अन्यः प्रश्नः जागर्ति, कः इत्युक्ते शुक्लः इति उदाहरणं भवति इदानीम् उक्तं। इदानीं शुक्लः इत्यत्र तत्र ग्लै धातुः, ग्लै धातौ आकारः लकारः तत्र सम्प्रसारणप्रवृत्तियोग्यः अस्ति। इदानीं तत्र तदेव यदि सम्प्रसारणप्रवृत्तियोग्यः धातुः अस्ति तदा किं कर्तव्यम् इति चिन्तनीयम्। इदानीं ग्लै धातुः अस्ति, लकारः अस्ति, परन्तु लकारसत्तामात्रेण सम्प्रसारणम् अस्ति इति वक्तुं न शक्यते। यथा ग्रैज्यावलिव्यधि इति सूत्रे वा वचिस्वपि इति सूत्रेण वा ग्लै धातुः तत्र नास्ति इति कृत्वा सम्प्रसारणवर्णसत्तामात्रं तत्र पर्याप्तं नास्ति।
सम्प्रसारण प्रवृत्तियोग्यता भविता भवेत्। इदा सम्प्रसारण प्रवृत्तियोग्यता यत्र भवति तदा एव अनेन डप्रत्ययेन भवति। ग्लै इत्यत्रापि सम्प्रसारण वर्णः अस्ति। सम्प्रसारण प्रवृत्तिः इत्युक्ते लकारः यन् तस्य स्थाने लुकारः भवितुमर्हति इति कृत्वा तादृश अत्यल्पयोग्यता अस्ति, परन्तु तत्र तथा विधीयमानसूत्रं किमपि नास्ति। अस्तु पश्यामः। एवम् एवम् एवं वस्तुतः अद्य बहु सूत्राणि द्रष्टव्यानि चित्तं, परन्तु मध्ये एकमेव सूत्रं जातमस्ति दत्वा आह्वः प्रह्वः सिद्धम्। अनन्तरं सुपिस्तः वयम् अग्रिमकक्षायां गच्छामः। वस्तुतः एवं चिन्तनेन आनन्दः जायते, सूत्राणि अग्रे न गच्छन्ति इति दुःखमपि जायते। उभयमपि भवति। तदेव उक्तं बालमनोरमे उक्तं, तदेव मया उक्तं प्रायः बालमनोरमायां विद्यमानमेव उक्तं। अस्तु, वयं केषामपि प्रश्नाः सन्ति तर्हि प्रष्टुं शक्नुमः, अन्यथा वयम् अग्रिमकक्षायां गच्छामः। तदेव चिन्तयामि, यावत् शीघ्रं एवं विधं किमपि स्थापयामः इति चिन्त्यते, पश्यामः। अस्तु, धन्यवादः। नमो नमः। अग्रिमकक्षायां गच्छामः।
Audience should have auditorium experience. So further, whatever effort I have to put in, however difficult it is for us, we do all of it. What are they doing? Action live locations. We didn't use any green screens. It's all live locations except for the creatures, except for nothing. That is what we were really shocked. We went to very different places to shoot all these things. All of those were live locations. But shooting in live locations in such locations was more difficult than doing in definitely. But yes, we wanted to deliver something that looks very real, something that is natural. So we went until there to achieve that kind of visual. That's one thing. And about the second question, the new wave of Malayalam, we're all really very proud. I am particularly very happy being, if I may say, a part of Indian superheroes. I'm very happy that a new Indian superwoman is out there, and I wish someday all these superheroes will collaborate in one Indian film and make it a real big Indian film out there in the market. Mindal Murli, Loka, Hanuman, or Veda from Virai, all these people should come together one day, and I hope an Avengers Endgame should happen. Yeah. What is the fixation with this supernatural films? What Bruce Universe is out of box thoughts? We know that it is a high-risk reward, this is a high-class film. So, what is that fixation? What is actually driving you towards this subject? So, new kind of films is not at all necessary. Doing the same thing is always risk. So, I particularly, I think the child inside me is still alive, who dreams about impossible things. So, those are not possible in real life. So, we are doing those in films. And also when I want to find stories which are relevant across age groups, which is clean and to deliver auditorium experience, these are the kind of films that I'm finding. So yeah, that's how it is. Sir, speaking about Jairam Sport, his first film, Amara, it's like you are now going to speak about two different men. Chinna. Chinna. Having quality Chinna. చేస్తాను. So,